आदौ कर्मप्रसङ्गात् कलयति कलुषं मातृकुक्षौ स्थितं मां विण्मोत्रामेध्यमध्ये क्वथयति नितरां जाठरो जातवेदाः यद्यद्वै तत्र दुःखं व्यथयति नितरां शक्यते केन वक्तुम् क्षन्त व्यो मे पराधः शिव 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 भो श्रीमहादेव शम्भो बाल्ये दुःखातिरेकोमलुलितवपुः स्तन्यपाने पिपासा नो शक्तश्चेन्द्रियेभ्यो भवगुणजनिताः जन्तवो मां तु दन्ती नानारोगादिदुःखाद्रुदनपरवशः शङ्करन्न स्मरामि क्षन्तव्यो मे पराधशिव शिव शिव भो श्रीमहादेव शम्भो प्रौढोऽहं यौवनस्थो विषयविषधरैः पञ्चभिर्मर्म दष्टो नष्टो विवेकः सुतधनयुवतिस्वादुसौख्ये निषण्णः शैवी चिन्ताविहीनं मम हृदयमहो मानगर्वाधिरूढम् क्षन्तव्यो मे पराध शिव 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 भो श्रीमहादेव शम्भो वार्धक्ये चेन्द्रियाणां विगत गतिमतिः चाधिदैवादितापैः पापैरोगैर्वियोगैस्त्वनवसितवपुः प्रौढहीनं च दीनम् मिथ्या मोहाभिलाषैर्भ्रमति मम मनो धूर्जेध्यानशनम क्षंत मे मेंध शिव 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 भोश्रीमहांभ स्ना प्रत्यूष कालेपन विधि विधांगांगय पूजार्थं वा कदाचिद्बहुतरगहनात् खण्डबिल्विदलानि नानीता पद्ममाला सरसि विकसिता गन्धधूपैस्त्वदर्थं क्षन्तौ व्यो शिव शिव भो श्रीमहादेव शम्भो दुग्धैर्मध्वाज्ययुक्तैर्दधिसितसहितैः स्नापितं नैव लिङ्गम् नो लिप्तं चन्दनाद्यैः कनकविरचितैः पूजितं प्रसूनैः धूपैः कर्पूरदीपैर्विविधरसयुतैः नैव भक्ष्योपहारैः क्षन्तव्यो मे पराधशिव शिव शिव भो श्रीमहादेव शम्भो नो शक्यं स्मार्तकर्म प्रतिपदगहनप्रत्यवायाकुलाख्यम् श्रोते वार्ता कथम मे ब्रह्ममार्गानुसारे ज्ञातो धर्मो विचारे श्रवणमननयो मननयो हो किम् निदिध्यासितव्यम् क्षन्तव्यो मे पराधः शिव शिव श्रीमहादेव शम्भो ध्यात्वा चित्ते शिवाख्यं प्रचुरतरधनं नैव दत्तं द्विजेभ्यो हव्यन्ते वदने नार्पितं बीजमन्त्रैः नो तम गांगतीरे व्रतजप नियम रुद्रजाप्यन वेद क्षंत व्यो मे पर शिव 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 भोश्रीमहांभ नग्नोंसंगशुस्त्रिगुण ध्वस्तमोहांधकारो नासाग्रेऽन्यस्तदृष्टिर्विदितभवगुणो नैव दृष्टः कदाचित् उन्मन्यावस्थया त्वां विगतकलिमलं शङ्करन्न स्मरामि क्षन्तव्यो मे शिव शिव भो श्रीमहादेव शम्भो स्थि स्थाने सरोजे शांते स्वांते प्रलीने प्रकटित विभवे ज्योतिरूपे शिवाख्य लिंगज्ञे ब्रह्मवाक्ये सकलतुगत शंकर क्षन्त व्यो मे पराधः शिव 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 भो श्रीमहादेव शम्भो हृद्यं वेदान्तवेद्यं हृदयसरसिजे दीप्तमुद्यत्प्रकाशम् सत्यं शान्तस्वरूपं सकलमुनिमनःपद्मषण्डैकवेद्यम् जाग्रस्व सुषुप्त त्रिगुण विरहित शंकर स्मरामी क्षंत मे मेंध शिव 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 भोश्रीमहादेव शंभो शेखरे स्मर हरे गंगाधरे शंकरे सर्पैर भूषित कंठ कर्णविवरे नेत्रोत्थ वैश्वानरे दन्तित्व कृतसुंदराम्बर धरे हरे मोक्षार्थं गुरुचित्तवृत्ति मचलाम अन्येस्तु किम् कर्मभिः किं वा नेन धनेन वाजिकरिभिः प्राप्तेन राज्येन किम् किं वा पुत्रकलत्रमित्रपशुभिः देहेन गेहेन किम् ज्ञात्वयि तत्क्षणभङ्गुरं सपदिरे त्याज्यं मनो दूरतः स्वात्मार्थं गुरुवाक्यतो भजमन श्रीपार्वतीवल्लभम् पौरोहित्यं रजनिचरितं ग्रामणीत्वं नियोगो माठापत्यं ह्यनृतवचनं साक्षिवादः परान्नम् ब्रह्म खलजनरतिः प्राणिनां निर्दयत्वम् मा भूदेवं मम पशुपते जन्मजन्मान्तरेषु आयुर्नश्यति पश्यतां प्रतिदिनं याति यौवनम् प्रत्यायान्ति गताः पुनर्नदिवसाः कालो जगद्भक्षकः लक्ष्मीस्तोयतरङ्गभङ्गचपला विद्युच्चलं जीवितं तस्मान् मां शरणागतं करुणया त्वं रक्ष रक्षाधुना वन्दे देवमुमापतिं सुरगुरुम् वन्दे जगत्कारणं वन्दे पन्नगभूषणं मृगधरं वन्दे पशूनां पतिं वन्दे सूर्यशशाङ्कवन्निनयनं वन्दे मुकुन्दप्रियं वन्दे भक्तजनाश्रयं च वरदं वन्दे शिवं शङ्करम् गात्रं भस्मसितं सितं च हसितं हस्ते कपालं सितं कपालंसितं सितं सितश्च वृषभः कर्णे सिते कुण्डले गङ्गाफेनसिता जटा पशुपते चन्द्रःसितो मूर्धनी सोऽयं सर्वसितो ददातु विभवं पापक्षयं सर्वदा करचरणकृतं वा कायजं कर्मजं वा श्रवणनयनजं वा मानसं वापराधम् विहितमविहितं वा क्षमस्व जय जय करुणाब्धे श्रीमहादेव शम्भो इति श्रीमत्परमहंसपरिव्राजकाचार्यस्य श्रीगोविन्दभगवत्पूज्यपादशिष्यस्य श्रीमच्छङ्करभगवतः कृतौ श्रीशिवापराधक्षमापणास्तोत्रम् सम्पूर्णम्